ॐ श्री श्रीसरस्वती अष्टोत्तरशतनामावली ॐ सरस्वत्यै नमः ॐ महाभद्रायै नमः ॐ महामायायै नमः ॐ वरप्रदायै नमः ॐ श्रीप्रदायै नमः ॐ पद्मनिलयायै नमः ॐ पद्माक्षै नमः ॐ पद्मवक्त्राय नमः ॐ शिवानुजाय नमः ॐ पुस्तकद्रुते नमः ॐ ज्ञानसमुद्रायै नमः ॐ रमायै नमः ॐ परायै नमः ॐ कामरूपायै नमः ॐ महाविद्यायै नमः ॐ महापातकनासिन्यै नमः ॐ महाश्रेयायै नमः ॐ मालिन्यै नमः ॐ महाभोगायै नमः ॐ महाभुजायै नमः ॐ महाभाग्यायै नमः ॐ महोत्साहाय नमः ॐ दिव्याङ्गायै नमः ॐ सुरवन्दितायै नमः ं महाकाल्यै नमः ॐ महापाशाय नमः वो महाकाराय नमः ॐ महाङ्कुशाय नमः वं सीतायै नमः वं विमलायै नमः वो विश्वायै नमः वो विज्जुन्मालायै नमः वो वैष्णव्यै नमः ॐ चन्द्रिकायै नमः ॐ चन्द्रवदनायै नमः ॐ चन्द्रलेखाविभूषितायै नमः ॐ सावित्र्यै नमः ॐ सुरसायै नमः ॐ देव्यै नमः ॐ दिव्यालङ्कारभूषितायै नमः ॐ वाग्देव्यै नमः ॐ वसुधेयायै नमः ॐ तीव्रायै नमः ॐ महाभद्रायै नमः ॐ महाबलायै नमः ॐ भोगदायै नमः ॐ बारच्यै नमः ॐ बामायै नमः ॐ गोविन्दायै नमः ॐ गोमच्यै नमः ॐ शिवायै नमः जटिलायै नमः वं विञवासाय नमः वों विञ्जाचलविराजितायै नमः वो चण्डिकायै नमः वं वैष्णव्यै नमः वं ब्राह्म्यै नमः वं ब्रह्मज्ञानैकसाधनाय नमः वों सौदामन्यै नमः वं सुदामुच्चै नमः ॐ सुभद्रायै नमः ॐ सुरपूजितायै नमः ॐ सुवासिन्यै नमः ॐ सुनासायै नमः ॐ विनिद्रायै नमः ॐ पद्मलोचनायै नमः ॐ विद्यारूपायै नमः ॐ विशालाक्षै नमः ॐ ब्रह्मजायायै नमः ं महाफलायै नमः वो त्रयीमुच्यै नमः वों त्रिकालग्नायै नमः वो त्रिगुणाय नमः वो शास्त्ररूपिण्यै नमः वो संवासुरप्रमदीन्यै नमः वो सुबदायै नमः वो सर्वात्मिकायै नमः वो रक्तबीजनिहन्त्रे नमः चामुण्डायै नमः वों अम्बिकायै नमः वों मुण्डकाय प्रहरणाय नमः वों धूम्रलोचनमद्दनायै नमः वों सर्वदेवस्तुतायै नमः वों सौम्यायै नमः वों सुरासुरनमस्कृतायै नमः वों कालरात्र्यै नमः ॐ कलदारायै नमः ॐ ॐपसौभाग्यदायिन्यै नमः ॐ वाग्देव्यै नमः ॐ वरारोहायै नमः ॐ वाराह्यै नमः ॐ वारिजासनायै नमः ॐ चित्राम्बरायै नमः ॐ चित्रगन्धायै नमः ॐ चित्रमार्यविभूषितायै नमः ॐ कान्तायै नमः ॐ कामप्रदायै नमः ॐ वञजाय नमः वों विद्याधरसुपूजिताय नमः ॐ श्वेताननायै नमः ॐ नीलभुजायै नमः ॐ चतुर्वर्गफलप्रदायै नमः वं चतुरानसाम्राज्यै नमः वो रक्तमज्जायै नमः वो निरञ्जनायै नमः वो हंसासनाय नमः वं नीलजङ्गायै नमः वं ब्रह्मविष्णुसेवात्मिकायै नमः